प्रिय दर्शकों नमस्कार। आज रमा एकादशी एवं गोवत्सा द्वादशी तिथि है। आज के दिन भगवान विष्णु जी का जगन मंगल कवचम स्तोत्र का पाठ करने जा रहे हैं। इस स्तोत्र का पाठ करने से सभी प्रकार के संकट दूर होते हैं, सुख शांति सौभाग्य एवं धन की प्राप्ति होती है, शीघ्र सफलता मिलती है। पाठ आप अवश्य श्रवण करें। आइए पाठ शुरू करते हैं। जगन मंगल कवच स्तोत्रम श्री गणेशाय नमः, श्री राधा रमणाय नमः, श्री सनत कुमार उवाच। ब्रूहि मे कवचम ब्रह्मन् जगन् मंगल मंगलम पूज्यं पुण्य स्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच श्रृणु वक्ष्यामि विप्रेन्द्र कवचम परमाद्भुतम् श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा, मया दत्तं च धर्माय तेन नारायणर्षये, ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने। अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं, यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवापुनुयुः, ऋषिश्चन्दश्च सावित्री देवो नारायणः स्वयं, धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं, गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं, गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः, गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः, वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः, नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः, पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकम्, पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं, नासाञ्च नखरं पातु नरसिंह स्वयं प्रभुः, सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः, प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं, पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः, पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं, अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं, जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा, पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतम्। सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम्, इदं कवचमिष्टं च पूजाकाले च यः पठेत्, हरिदास्यमवाप्नोति गोलोको वासमुत्तमम्। इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः। श्रीगणेशाय नमः, श्रीराधारमणाय नमः, श्रीसनत्कुमार उवाच। ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलम् पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा, मया दत्तं च धर्माय तेन नारायणर्षये, ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने। अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं, यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवापुनुयुः, ऋषिश्चन्दश्च सावित्री देवो नारायणः स्वयं, धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं, गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं, गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः, गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः,
वक्षस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभकङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासाञ्च नखरं पातु नरसिंह स्वयं प्रभुः सर्वेश्वरश्च सर्वांगं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सतां इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोको वाशमुत्तमम् इहैव हरिभक्तिञ्च जीवन्मुक्तो भवेन्नरः श्रीगणेशाय नमः श्रीराधारमणाय नमः श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्षये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्चन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभकङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासाञ्च नखरं पातु नरसिंह स्वयं प्रभुः सर्वेश्वरश्च सर्वांगं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम् इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोको वाशमुत्तमम् इहैव हरिभक्तिञ्च जीवन्मुक्तो भवेन्नरः श्रीगणेशाय नमः श्रीराधारमणाय नमः श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा
या दत्तं च धर्माय तेन नारायणर्षये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्चन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासाञ्च नखरं पातु नरसिंह स्वयं प्रभुः सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम् इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोको वाशमुत्तमम् इहैव हरिभक्तिञ्च जीवन्मुक्तो भवेन्नरः श्रीगणेशाय नमः श्रीराधारमणाय नमः श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलम् पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः ब्रह्मोवाच शृणुवक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्षये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्चन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासाञ्च नखरं पातु नरसिंह स्वयं प्रभुः सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम्
इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सतां इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोको वाशमुत्तमम् इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः श्री गणेशाय नमः श्री राधारमणाय नमः श्री सनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलम् पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्षये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्चन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभकङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासाञ्च नखरं पातु नरसिंहः स्वयं प्रभुः सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम् इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोको वाशमुत्तमम् इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः श्री गणेशाय नमः श्री राधारमणाय नमः श्री सनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलम् पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्षये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्चन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः
नाभिं पातु पद्मनाभकङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासाञ्च नखरं पातु नरसिंह स्वयं प्रभुः सर्वेश्वरश्च सर्वांगं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा पातु वृंदावने सश्च मां भक्तं शरणागतं इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सतां इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोको वाशमुत्तमम् इहैव हरिभक्तिञ्च जीवन्मुक्तो भवेन्नरः श्रीगणेशाय नमः श्रीराधारमणाय नमः श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्षये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं गण्डयुग्मं च गोविन्दः कर्णयुग्मं च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभकङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकम् पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासाञ्च नखरं पातु नरसिंह स्वयं प्रभुः सर्वेश्वरश्च सर्वांगं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा पातु वृन्दावने सश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सतां इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोको वाशमुत्तमम् इहैव हरिभक्तिञ्च जीवन्मुक्तो भवेन्नरः श्रीगणेशाय नमः श्रीराधारमणाय नमः श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्षये
ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकं पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासाञ्च नखरं पातु नरसिंहः स्वयं प्रभुः सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतं सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम् इदं कवचमिष्टं च पूजाकाले च यः पठेत् हरिदास्यमवाप्नोति गोलोको वासमुत्तमम् इहैव हरिभक्तिञ्च जीवन्मुक्तो भवेन्नरः श्रीगणेशाय नमः श्रीराधारमणाय नमः श्रीसनत्कुमार उवाच ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलं पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः ब्रह्मोवाच शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा मया दत्तं च धर्माय तेन नारायणर्षये ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकम् पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं नासाञ्च नखरं पातु नरसिंहः स्वयं प्रभुः सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयं अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा पातु वृन्दावनेशश्च मां भक्तं शरणागतम् इति ते कथितं वत्स कवचं परमाद्भुतम्
सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम्। इदं कवचमिष्टं च पूजा काले च यः पठेत्। हरिदास्यमवाप्नोति गोलोको वाशमुत्तमम्। इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः। श्रीगणेशाय नमः। श्रीराधारमणाय नमः। श्रीसनत्कुमार उवाच, ब्रूहि मे कवचं ब्रह्मन् जगन्मङ्गलमङ्गलम्। पूज्यं पुण्यस्वरूपं च कृष्णस्य परमात्मनः। ब्रह्मोवाच, शृणु वक्ष्यामि विप्रेन्द्र कवचं परमाद्भुतं। श्रीकृष्णेनैव कथितं मह्यं च कृपया पुरा। मया दत्तं च धर्माय तेन नारायणर्षये। ऋषिणा तेन तद्दत्तं सुभद्राय महात्मने। अतिगुह्यतमं शुद्धं परं स्नेहाद्वदाम्यहं। यद्धृत्वा पठनात् सिद्धाः सिद्ध्यादि प्राप्नुवन्ति च। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। ऋषिश्छन्दश्च सावित्री देवो नारायणः स्वयं। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। ॐ राधे सोमे शिरः पातु कण्ठं राधेश्वरः स्वयं। गोपीशश्चक्षुषी पातु तालुञ्च भगवान् स्वयं। गण्डयुग्मञ्च गोविन्दः कर्णयुग्मञ्च केशवः। गलं गदाधरः पातु स्कन्धं कृष्णः स्वयं प्रभुः। वक्षःस्थलं वासुदेवश्चोदरं चापि सोच्युतः। नाभिं पातु पद्मनाभः कङ्कालं कंससूदनः। पुरुषोत्तमः पातु पृष्ठं नित्यानन्दो नितम्बकम्। पुण्डरीकः पादयुग्मं हस्तयुग्मं हरिः स्वयं। नासां च नखरं पातु नरसिंह स्वयं प्रभुः। सर्वेश्वरश्च सर्वाङ्गं सततं मधुसूदनः। प्राच्यां पातु च रामश्च वह्नौ वंशीधरः स्वयं। पातु दामोदरो दक्षे नैऋत्ये च नरोत्तमः। पश्चिमे पुण्डरीकाक्षो वायव्यां वामनः स्वयम्। अनन्तश्चोत्तरे पातु ऐशान्यामीश्वरः स्वयं। जले अस्थले चान्तरिक्षे स्वपने जागरणे तथा। पातु वृन्दावनेशश्च मां भक्तं शरणागतम्। इति ते कथितं वत्स कवचं परमाद्भुतं। सुखदं मोक्षदं सारं सर्वसिद्धिप्रदं सताम्। इदं कवचमिष्टं च पूजाकाले च यः पठेत्। हरिदास्यमवाप्नोति गोलोको वाशमुत्तमम्। इहैव हरिभक्तिं च जीवन्मुक्तो भवेन्नरः। श्रीनारदपाञ्चरात्रे ज्ञानामृतसारे प्रथमैकरात्रे ब्रह्मनारदसंवादे जगन्मङ्गलकवचं सम्पूर्णम्। प्रिय दर्शकों, गोवत्सा द्वादशी एवं रमा एकादशी के दिन आप इस स्तोत्र के 11 पाठ यदि श्रवण करते हैं तो आपके घर में निश्चित ही सुख शांति एवं सर्व कार्य सिद्ध होंगे। आप पाठ अवश्य श्रवण करें। यदि हमारे चैनल में आप नए हैं तो चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें एवं बेल आइकन के बटन को दबाएँ ताकि आगामी वीडियो की सूचना आप तक पहुँच सके। मिलते हैं अगले वीडियो में। जय श्री राम।